ॐ अच्युताय नमः। अनन्ताय नमः। गोविन्दाय नमः। केशव नारायण माधव गोविन्द विष्णु मधुसूदन त्रिविक्रम वामन श्रीधर हृषीकेश पद्मनाभ दामोदर। शुक्लाम्बरधरम् विष्णुम् शशिवर्णम् चतुर्भुजम् प्रसन्नवदनम् ध्यायेत् सर्वविघ्नोपशान्तये। ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओमापो ज्योतिरसोऽमृतम् ब्रह्म भूर्भुवः सुवरोम्। ममोपात्त समस्त दुरितक्षयद्वारा श्रीपरमेश्वरप्रीत्यर्थम् प्रातः सन्ध्याम् उपासिष्ये। ॐ श्रीकेशवाय नमः। आपोहिष्ठामयो भुवः तान ऊर्जे दधातना महेरणाय चक्षसे। यो वः शिवतमो रसः तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामवः। यस्य क्षयाय जिन्वथा आपो जनयथा च नः। ॐ भूर्भुवः सुवः। सूर्यश्च मामन्युश्च मन्युपतयश्च मन्युकृतेभ्यः पापेभ्यो रक्षन्ताम्। यद्रात्र्या पापमकारिषम् मनसा वाचा हस्ताभ्याम् पद्भ्यामुदरेण शिष्ण्या रात्रिस्तदवलुम्पतु। यत्किञ्च दुरितम् मयि इदमहम् माममृतयोनौ सूर्ये ज्योतिषि जुहोमि स्वाहा। अच्युताय नमः। अनन्ताय नमः। गोविन्दाय नमः। केशव नारायण माधव गोविन्द विष्णु मधुसूदन त्रिविक्रम वामन श्रीधर हृषीकेश पद्मनाभ दामोदर। दधिक्राविण्णो अकारिषम् जिष्णोरश्वस्य वाजिनः सुरभिनो मुखाकरत् प्रण आयोगुं शितारिषत्। आपोहिष्ठामयो भुवः तान ऊर्जे दधातना महेरणाय चक्षसे। यो वः शिवतमो रसः तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामवः। यस्य क्षयाय जिन्वथा आपो जनयथा च नः। ॐ भूर्भुवः सुवः। ॐ भूर्भुवः सुवः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः सुवः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः सुवः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओमापो ज्योतिरसोऽमृतम् ब्रह्म भूर्भुवः सुवरोम्। ममोपात्त समस्त दुरितक्षयद्वारा श्रीपरमेश्वरप्रीत्यर्थम् प्रातः सन्ध्या कालातीत प्रायश्चित्त अर्घ्यप्रदानं करिष्ये। ॐ भूर्भुवः सुवः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः सुवः। असावादित्यो ब्रह्मा ब्रह्मैवाहमस्मि। अच्युताय नमः। अनन्ताय नमः। गोविन्दाय नमः। केशव नारायण माधव गोविन्द विष्णु मधुसूदन त्रिविक्रम वामन श्रीधर ऋषिकेश पद्मनाभ दामोदर। आदित्यं तर्पयामि सोमं तर्पयामि अङ्गारकं तर्पयामि बुधं तर्पयामि बृहस्पतिं तर्पयामि शुक्रं तर्पयामि शनैश्चरं तर्पयामि राहुं तर्पयामि केतुं तर्पयामि। केशवं तर्पयामि, नारायणं तर्पयामि, माधवं तर्पयामि, गोविन्दं तर्पयामि, विष्णुं तर्पयामि, मधुसूदनं तर्पयामि, त्रिविक्रमं तर्पयामि, वामनं तर्पयामि, श्रीधरं तर्पयामि, हृषीकेशं तर्पयामि, पद्मनाभं तर्पयामि, दामोदरं तर्पयामि। ॐ अच्युताय नमः, अनन्ताय नमः, गोविन्दाय नमः। केशव, नारायण, माधव, गोविन्द, विष्णु, मधुसूदन, त्रिविक्रम, वामन, श्रीधर, हृषीकेश, पद्मनाभ, दामोदर। शुक्लाम्बरधरम् विष्णुम् शशिवर्णम् चतुर्भुजम् प्रसन्नवदनम् ध्यायेत् सर्वविघ्नोपशान्तये। ॐ भूः, ॐ भुवः, ॐ सुवः, ॐ महः, ॐ जनः, ॐ तपः, ॐ सत्यम्, ॐ तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओमापो ज्योतिरसोऽमृतम् ब्रह्म भूर्भुवः सुवरोम्। ममोपात्त समस्त दुरितक्षयद्वारा श्रीपरमेश्वरप्रीत्यर्थम् प्रातः सन्ध्या गायत्री महामन्त्रजपम् करिष्ये। प्रणवस्य ऋषिर्ब्रह्मा देवी गायत्री छन्दः परमात्मा देवता। भूरादि सप्त व्याहृतीनाम् अत्रि भृगु कुत्स वसिष्ठ गौतम काश्यप आङ्गीरस ऋषयः। गायत्री उष्णिक् अनुष्टुप् बृहती पंक्ति तृष्टुप् जगत्यश्छन्दांसि अग्नि वायु अर्क वागीश वरुण इन्द्र विश्वे देवा देवताः। ॐ भूः, ॐ भुवः, ॐ सुवः, ॐ महः, ॐ जनः, ॐ तपः, ॐ सत्यम्, ॐ तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओमापो ज्योतिरसोऽमृतम् ब्रह्म भूर्भुवः सुवरोम्। आयात्विति अनुवाकस्य वामदेव ऋषिः अनुष्टुप् छन्दः गायत्री देवता। आयातु वरदा देवी अक्षरम् ब्रह्म संमितम् गायत्रीं छन्दसाम् मातेदम् ब्रह्म जुषस्वनः। ओजोऽसि सहोऽसि बलमसि भ्राजोऽसि देवानाम् धाम नामासि विश्वमसि विश्वायुः सर्वमसि सर्वायुरभिभूरों गायत्रीमावाहयामि, सावित्रीमावाहयामि, सरस्वतीमावाहयामि। सावित्र्या ऋषिर्विश्वामित्रः निचृद्गायत्री छन्दः सविता देवता। ॐ भूर्भुवः सुवः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः सुवः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः सुवः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः सुवः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः सुवः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः सुवः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूः, ॐ भुवः, ॐ सुवः, ॐ महः, ॐ जनः, ॐ तपः, ॐ सत्यम्, ॐ तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओमापो ज्योतिरसोऽमृतम् ब्रह्म भूर्भुवः सुवरोम्। प्रातः सन्ध्या गायत्री उपस्थानम् करिष्ये। उत्तमे शिखरे देवी भूम्याम् पर्वतमूर्धनि। ब्राह्मणेभ्यो ह्यनुज्ञानम् गच्छ देवि यथा सुखम्। मित्रस्य चर्षणी धृतश्रवो देवस्य सानसिम् सत्यम् चित्रश्रवस्तमम्। मित्रो जनान् यातयति प्रजानन् मित्रो दाधार पृथिवीमुतद्याम्। मित्रः कृष्टीरनिमिषाभिचष्टे सत्याय हव्यम् घृतवद्विधेम। प्रसमित्तमर्तो अस्तु प्रयस्वान् यस्त आदित्य शिक्षति व्रतेन। न हन्यते न जीयते त्वोतो नैनमगुंहो अश्नोत्यन्तितो न दूरात्। सन्ध्यायै नमः, सावित्र्यै नमः, गायत्र्यै नमः, सरस्वत्यै नमः, सर्वाभ्यो देवताभ्यो नमो नमः। कामोकारिषीन्मन्युरकारिषीन्नमो नमः। अभिवादये वैश्वामित्र आघमर्षण कौशिक त्रयार्षेय प्रवरान्वित कौशिकगोत्रः आपस्तम्बसूत्रः यजुःशाखाध्यायी श्रीकृष्णशर्मा नामाहम् अस्मि भोः। प्राच्यै दिशे नमः, दक्षिणायै दिशे नमः, प्रतीच्यै दिशे नमः, उदीच्यै दिशे नमः, ऊर्ध्वाय नमः, अधराय नमः, अन्तरिक्षाय नमः, भूम्यै नमः, ब्रह्मणे नमः, विष्णवे नमः, मृत्यवे नमः। यमाय नमः, यमाय धर्मराजाय मृत्यवे चान्तकाय च वैवस्वताय कालाय सर्वभूतक्षयाय च औदुम्बराय दघ्नाय नीलाय परमेष्ठिने वृकोदराय चित्राय चित्रगुप्ताय वै नमः। चित्रगुप्ताय वै नम ॐ नम इति। नर्मदायै नमः प्रातः, नर्मदायै नमो निशि, नमोऽस्तु नर्मदे तुभ्यं त्राहि मां विषसर्पतः। अपसर्पसर्पभद्रन्ते दूरं गच्छ महायशः। जनमेजयस्य यज्ञां ते अस्तीकवचनं स्मरन्। जरत्कारोर्जरत्कार्वां समुत्पन्नो महायशाः। अस्तीकः सत्यसन्धो मां पन्नगेभ्योऽभिरक्षतु। पन्नगेभ्योऽभिरक्षत्वों नम इति। ऋतगं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गळम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमः। विश्वरूपाय वै नम ॐ नम इति। नमः सवित्रे जगदेकचक्षुषे जगत्प्रसूतिस्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरिञ्चि नारायण शङ्करात्मने। ध्येयः सदा सवितृमण्डलमध्यवर्ती नारायणः सरसिजासनसन्निविष्टः केयूरवान् मकरकुण्डलवान् किरीटीहारी हिरण्मयवपुः धृतशङ्खचक्रः। शङ्खचक्रगदापाणे द्वारकानिलयाच्युत गोविन्दपुण्डरीकाक्षरक्ष मां शरणागतम्। आकाशात् पतितं तोयं यथा गच्छति सागरम्। सर्वदेव नमस्कारः केशवं प्रति गच्छति। केशवं प्रति गच्छत्यों नम इति। अभिवादये वैश्वामित्र आघमर्षण कौशिक त्रयारिषेय प्रवरान्वित कौशिकगोत्रः आपस्तम्बसूत्रः यजुःशाखाध्यायी श्रीकृष्णशर्मनामाहम् अस्मि भोः। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। अच्युताय नमः, अनन्ताय नमः, गोविन्दाय नमः, केशव नारायण माधव गोविन्द विष्णु मधुसूदन त्रिविक्रम वामन श्रीधर हृषीकेश पद्मनाभ दामोदर। अद्यानो देव सवितः प्रजावत्सावीः सौभगम् परादुष्वप्नियगुं सुवा विश्वानि देव सवितर्दुरितानि परासुवा यद्भद्रं तन्म आसुवा।